एयम आकाशवाणी संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका ऋचा झा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी श्वः नवदिल्ल्याः प्रगति मैदान इत्यत्र अस्य वर्षस्य बायोटेक स्टार्टअप एक्सपो इति जैव प्रौद्योगिकी नवोद्योग प्रदर्शन्याः उद्घाटनं करिष्यति। राष्ट्रपतिः ह्यः राष्ट्रपति भवने केन्द्रीय विश्वविद्यालयानां कुलाध्यक्षैः च साकं द्विदिवसीय सम्मेलनस्य उद्घाटनं कृतवान्। जम्मू कश्मीरस्य उपराज्यपालेन मनोज सिन्हा इत्यनेन अद्य ज्येष्ठ अष्टम्याः शुभावसरस्य पूर्व संध्यायां केन्द्र शासित प्रदेशस्य जनेभ्यः शुभकामना प्रदत्ता। प्रियाः श्रोतारः, देशे कोरोना महामारी संकटम् इदानीमपि पूर्णतो न दूरीभूतम्। अतः भवन्तः प्रार्थ्यन्ते यत् कोविड सूच्यौषधम् अवश्यमेव स्वीकुर्वन्तु, सहैव सुरक्षायाः उपायत्रयं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, दैहिक दूरताम् पालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी श्वः नवदिल्ल्याः प्रगति मैदान इत्यत्र अस्य वर्षस्य बायोटेक स्टार्टअप एक्सपो इति जैव प्रौद्योगिकी नवोद्योग प्रदर्शन्याः उद्घाटनं करिष्यति, एवञ्च अस्मिन्नवसरे जनानपि सम्बोधयिष्यति। द्विदिवसीया इयं प्रदर्शनी अस्मिन् मासे नवम दशम दिनांकयोः भविष्यति। अस्याः आयोजनं जैव प्रौद्योगिकी विभागः जैव प्रौद्योगिकी उद्योगानुसन्धान सहायता परिषद च कुरुतः। अस्य परिषदः स्थापनायाः दशवर्षपूर्ति अवसरे आयोजयिष्यमाणायाः अस्याः प्रदर्शन्याः विषयः अस्ति जैव प्रौद्योगिकी नवोद्योग नवाचारः आत्मनिर्भर भारतं प्रति इति। इयं प्रदर्शनी उद्यमी निवेशक वैज्ञानिक प्राशासनिकाधिकारी अन्य हितधारकेभ्यः एकं मञ्चम् उपलब्धं करिष्यति। प्रदर्शन्यां प्रायः 300 लघु विपणयः भविष्यन्ति। राष्ट्रपतिना रामनाथ कोविन्देन उक्तं यत् बृहत्तरं लक्ष्यं प्राप्तुं उच्च शिक्षा संस्थानानां गुणवत्तायां परिष्कारः अतीव महत्वपूर्णः अस्ति। असौ ह्यः सायंकाले केन्द्रीय विश्वविद्यालयानां कुलाध्यक्षैः राष्ट्रिय महत्वस्य संस्थानानां निदेशकैः च साकं द्विदिवसीय सम्मेलनस्य उद्घाटनं कृतवान्। तेन प्रसन्नता व्यक्तीकृता यत् अस्मिन् वर्षे भारतस्य 35 संस्थानानि गुणवत्ता क्रमांकने स्थानं प्राप्तानि। विगते वर्षे केवलं 29 संस्थानानि एव स्थानं प्राप्तानि आसन्। मार्ग परिवहन राजमार्ग मंत्री नितिन गडकरी ह्यः बिहारस्य पटनायां हाजीपुरे च 85.5 लाख करोड़ रूप्यकाणां निर्मास्यमाणानां 15 राष्ट्रिय जलमार्ग परियोजनानां उद्घाटनं कृतवान्, आधारशिलां च स्थापितवान्। अस्मिन् अवसरे नितिन गडकरी उक्तवान् यत् पटनायां गंगानद्यां निर्मितः अयं महात्मगांधी सेतुः बिहारस्य जीवनरेखा अस्ति। 21,000 खेलो इंडिया युवा खेल इत्यस्मिन् क्रीडा महोत्सवे महाराष्ट्रेण ह्यः सायं यावत् आहत्य 66 पदकानि विजितानि, तत्रैव हरियाणा राज्येन आहत्य 270 पदकानि विजितानि, किन्तु एतत् राज्यं 23 स्वर्ण पदकै 20 रजत पदकै 29 कांस्य पदकै च सह पदकतालिकायां द्वितीय स्थाने अस्ति। मणिपुर राज्यं 12 स्वर्ण पदकै 9 रजत पदकै 2 कांस्य पदकाभ्यां च सह पदकतालिकायां तृतीय स्थाने अस्ति। तमिलनाडु राज्यं चतुर्थ स्थानं संप्राप्तवत्, तत्रैव पंजाब राज्यं पदकतालिकायां पंचमे स्थाने अस्ति। जम्मू कश्मीरस्य उपराज्यपालेन मनोज सिन्हा इत्यनेन अद्य ज्येष्ठ अष्टम्याः शुभावसरस्य पूर्व संध्यायां केन्द्र शासित प्रदेशस्य जनेभ्यः शुभकामना प्रदत्ता। एकस्मिन् सन्देशे तेनोक्तं यत् अयं शुभावसरः धार्मिक जीवन प्रेम करुणा सद्भावनानां उत्सवः अस्ति। अस्य उत्सवस्य महत्वं विशेषतः जम्मू कश्मीरस्य कश्मीरी पण्डित समुदायेभ्यः अत्यधिकं धार्मिकं सांस्कृतिकं च वर्तते। प्रत्येकस्मिन् वर्षे जम्मू कश्मीरे खीर भवानी मेलकस्य आयोजनं भवति इति वार्ताः।